इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः शुभांगः इत्यत्र शुभानि अंगानि अस्य वर्तन्ते सः शुभांगः शुभानि शोभनानि समीचीनानि अंगानि उपकारकाणि शरीरादीनि वा यत्किञ्चित् रमणीयं स्वरूपम् अस्य वर्तते इत्यभिप्रायेण अपि इदं पदं प्रयोक्तुं शक्यते। अथवा अनुकूलानि यानि यानि भवन्ति तानि सर्वाणि शुभानि भगवतः वर्तन्ते इत्यभिप्रायेण अपि शुभांगः इति प्रयोक्तुं शक्यते। शुभधातोः कप्रत्यये शुभम् इति शब्दः शुभानि अंगानि यस्य वर्तन्ते सः शुभांगः शुभांगाय नमः। लोकसारंगः इति तदनन्तरं लोकधातोर्घञ् प्रत्यये लोकः इति शब्दः तथा सारंगः इत्युक्ते षट्पदः जन्तुविशेषः सारं संगृह्णाति इति सारं गच्छति इति सारंगः सारम् इत्युक्ते मधु सर्वेभ्यः पुष्पेभ्यो मधु संगृह्णात्ययं कीटः कः षट्पदात्मकः षट्पदः लोके यथा मधु संगृह्णाति सारं स्वीकरोति सः सारंगः तद्वत् भगवान् लोकसारंगः इति गीयते। लोकानां शुभं गृह्णाति सारंगसदृशत्वात् सारंगः सारंगैव सारंगः लोकसारंगः इति यद्वा लोक्यते अस्मिन् सर्वम् इति लोकः इति शब्देन वेदः उच्यते तस्य सारः लोकसारः प्रणवः स्वीक्रियते तेन प्रणवेन गम्यते ज्ञायते उपास्यते भगवान् इत्यभिप्रायेण लोकसारंगः इति गमधातोः डप्रत्ययः मुम् इति आगमो भवति। एवञ्च लोकसारंगः इति शब्दो लभ्यते लोकसारंगाय नमः इति। सुतन्तुः इत्युक्ते तत्र तनुते इति तन्तुः विस्तृतो भवति तनुविस्तारे इति धातुः तस्मात् धातोः तुन् प्रत्ययः विस्तृतो भवति इत्यर्थो लभ्यते विस्तृतो भवति कोऽर्थः अस्य शब्दस्य इत्युक्ते प्रपञ्चः तन्तुः नाम प्रपञ्चः अत्र तनुविस्तारे इति धातोः उत्पन्नत्वात् तन्तुशब्देन प्रकृते प्रपञ्चः उच्यते। शोभनः प्रपञ्चः तन्तुः अस्य वर्तते इति सुतन्तुः इति सुतन्तवे नमः। तन्तुवर्धनः तत्रापि पूर्वदेव तन्तुशब्दस्य प्रपञ्चः इत्यर्थः तं तन्तुं वर्धयति अयं भगवान् वर्धयति वृद्धधातोः ल्युः प्रत्ययः तन्तोः वर्धनः तन्तुवर्धनः इति षष्ठी समासः तन्तुवर्धनाय नमः। अनन्तरम् इन्द्रकर्मा इति इन्द्रकर्मा इन्द धातोः इनि प्रत्यये इन्द्रः एवं कृञ् धातोः मनिन् प्रत्यये कर्म इति शब्दः इन्द्रस्य कर्म इव अस्य कर्म इति इन्द्रकर्मा इति इन्द्रस्य यादृशं कर्म सर्वेषां देवानां परिपालनं तादृशं कर्म अस्य सर्वस्य प्रपञ्चस्य परिपालनं वर्तते इति कृत्वा इन्द्रकर्मा इति। अथवा श्रेष्ठः इत्यर्थः इन्द्रशब्दस्य तर्हि इन्द्रं कर्म श्रेष्ठं कर्म अस्य इति इन्द्रकर्मा इन्द्ररूपं कर्म श्रेष्ठकर्म भगवान् इत्यर्थे इन्द्रकर्मा इति इन्द्रकर्मणे नमः इति चतुर्थ्यां प्रयोक्तव्यम्। महाकर्म इत्यत्रापि महत् कर्म यस्य सः महाकर्म उत्कृष्टं कर्म महान्ति कर्माणि यस्य कर्मशब्दस्य क्रियते इति कर्म इति व्युत्पत्त्या प्रपञ्चः इत्यपि अर्थः वक्तुं शक्यते। तथा च महान्ति कर्माणि भूतानि सृज्यमानानि भूतानि यस्य सः महाकर्मा भगवान् महाकर्मा इति स्तूयते। महाकर्मणे नमः। कृतकर्मा
अत्रापि कृतं कर्म यस्यः येन सः कृतकर्म कृतं स्वकीयं धर्मात्मकं कर्म अनेन इति कृतकर्मा कृतकर्मणे नमः कृतागमः कृतः आगमः अनेन इति कृतागमः तस्य महतो भूतस्य निश्चसितमेतद् यदुर्वेदो यजुर्वेदः इत्यादि श्रुतिः समग्रोऽपि वेदः भगवता स्मृत्वा उपदिष्टः इति श्रावयति एतदनुसारेण कृतागमः इति पदं प्रयुक्तम् आगमशब्दस्य वेद इत्यर्थः आ उपसर्गपूर्वक गमधातोः करणे अप् प्रत्ययः आगमः इति भवति आगम्यते ज्ञायते अनेन इति व्युत्पत्त्या आगमशब्दस्य वेद इत्यर्थः कृञधातोः कृतप्रत्यये कृतः इति शब्दः कृतः आगमः येन सह कृतागमः इति विग्रहः कृतागमाय नमः।